ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चूर्ध्वकेशभृत भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करो पाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भूव्यतस्थले। कण्टकेष्वगे दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठते नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मे तत्कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत। भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः। वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करो पाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगि दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठतेन्नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मे तत्कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं। व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं। भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं। वन्दे लोके कवीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत। भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः। वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगि दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठतेन्नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मेतत् कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कवीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृता भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृता। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृता। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भूविदस्थले। कण्टकेष्वगे दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरे भयषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठते नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मेतत् कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चूर्ध्वकेशभृत भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। पुरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तवन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान् मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगे दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठतेन्नरः शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत्कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मे तत्कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। पुरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तवन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान् मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुदा। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगिदुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रोचरेभयषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठते नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मेतत् कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कवीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत। भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः। वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुदा। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगिदुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रोचरेभयषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठते नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मेतत् कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः। वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करोपाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तपुन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान्मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भूविदस्थले। कण्टकेष्वके दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठतेन्नरः शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मेतत् कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति। ॐ भीं भीषणभैरवाय नमः। रौद्रं रौद्रावतारं हुतनयनयनं चोर्ध्वकेशं सुदंष्ट्रं व्योमाङ्गं भीमरूपं किनिकिनिरसमात् ज्वालमालावृताङ्गं भूतप्रेताधिनाथं करकमलयुगे खड्गपात्रे वहन्तं वन्दे लोके कबीरं त्रिभुवनविनुतं श्यामलं वीरभद्रं। ललाटे वीरभद्रे द्व्यात् चक्षुषे चोर्ध्वकेशभृत। भूमध्यं भूतनाथो व्यां नासिकां वीरविग्रहः। कपाली कर्णयुगलं कन्धरं नीलकन्धरः। वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत। करो पाशकरं पातु बाहु पातु महेश्वरः। उरुस्थलं चोग्रदंष्ट्रा नन्दात्मा घन्तवन्तभृत। रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत। मूर्धानं पञ्चमूर्धाव्यां निटलं निर्मलेद्भृतं। कपोलयुग्मं कपाली जिह्वा मे जीवनायकः। स्तनद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत। सर्वाङ्गुली सर्वनाथो नखान् मे नागभूषणः। पार्श्वयुग्मं शक्तिहस्तो सर्वागं देववल्लभः। सर्वकार्येषु मां पायात् भद्रकाली मनोहरः। ब्रह्मराक्षसपेशाल वेताल रणभूषमुद। सर्वेश्वर सदा पातु सर्वदेवो मदापहः। शीष्णोष्टनोष्टन्धक्कारे निन्मोनन् भुवितस्थले। कण्टकेष्वगे दुर्गेषु पर्वतेऽपि च दुर्गमे। शस्त्रास्त्रशास्त्रमुखल भूकव्याघ्रो चरेभयेषु च। राजात्रुपद्रवे चैव पायाच्छरभुरुतभृत। एतद्वीरभद्रस्य कवचं पठते नरः। शोकजं मृत्युभयं भुक्त्वा सुखं प्राप्नोति निश्चितम्। मोक्षार्थी मोक्षमाप्नोति धनार्थी धनदे धनं। विद्यार्थी लभते विद्यां जयार्थी जयमाप्नुयात्। देहान्ते शिवजायुज्य माप्नोति न संशयः। एतत् कवचमीशानि न देयं यस्य कस्यचित्। सुकुलीनाय शान्ताय शिवभक्तिरताय च। शिष्याय गुरुभक्ताय दातव्यं परमेश्वरी। तव स्नेहा मया प्रोक्त मे तत्कवचं महत्। गोपनीयं प्रयत्नेन त्वयैवं कुलसुन्दरी। त्वयैवं कुलसुन्दरी। ॐ नमः इति।